श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्यस्यां मालिकायाम् अद्य एकं श्लोकं जानीमः। सः श्लोकः अत्र युष्माकं पुरतः विद्यते। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर, दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। एतस्य श्लोकस्य पदच्छेदं पश्यामः। आदिदेव नमः तुभ्यं प्रसीद मम भास्कर, दिवाकर दिवा आकर दिवाकर नमः तुभ्यं प्रभा आकर प्रभाकर नमः अस्तु ते। एतस्य श्लोकस्य अन्वयं पश्यामः। आदिदेव तुभ्यं नमः, भास्कर मम प्रसीद, हे दिवाकर तुभ्यं नमः, हे प्रभाकर ते नमः अस्तु। अस्मिन् श्लोके भास्करस्य सूर्यस्य प्रार्थना अस्ति। एतस्य सामान्यार्थं वयम् इदानीं संस्कृतभाषया जानीमः। हे आदिदेव, सः प्रप्रथमदेवः अस्ति। अदितिनन्दनः आदित्यः अस्ति, अतः सः आदिदेवः अस्ति। हे आदिदेव तुभ्यं नमः, ते प्रणामः, नमो नमः। हे भास्कर, यः भाः करोति अर्थात प्रकाशं करोति, उत्पादयति, तादृशः अस्ति भास्करः। हे भास्कर तुभ्यं नमः, मम विषये प्रसीद, प्रसन्नः भव। इत्यस्मिन् अर्थे प्रसीद इति शब्दः प्रयुक्तः। हे दिवाकर तुभ्यं नमः, हे भास्कर, हे दिनकर तुभ्यं पुनः प्रणामः, ते नमः, नमस्ते। हे प्रभाकर, यः प्रभां करोति, प्रकाशं करोति, सः प्रभाकरः अस्ति। हे प्रभाकर तुभ्यं नमः, ते नमः अस्तु, प्रणामः अस्तु, मम प्रणामं स्वीकरोतु, मम नमांसि स्वीकरोतु, प्रसन्नः भवतु इति अत्र प्रार्थना अस्ति। अयं श्लोकः अनुष्टुप् छन्दसि विद्यते। एकवारं श्लोकं स्पष्टं सुन्दरं गायामः। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर, दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। एनं श्लोकं कण्ठपाठं कुर्वन्तु। शुभमस्तु। धन्यवादः।